शिवाय नमः। त्र्यम्बकाय नमः। सद्योजाताय नमः। तत्पुरुषाय नमः। महारुद्राय नमः। त्र्यम्बकाय नमः। स्वप्नेश्वराय नमः। सद्योजाताय नमः। तत्पुरुषाय नमः। भगवत महारुद्राय नमः। मीशमीशान निर्वाणरूपं विभुं व्यापकं ब्रह्मविदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेह निराकारोङ्कारमूलं तुर्यं गिराज्ञानगुप्तमिशं गिरीशं करालं महाकालकालं कृपालं गुणाकार संसारपारं नतोऽहं तुषाराद्रिशङ्कासगौरं गम्भीरं मनोद्भूतकोटिप्रभाश्रीशरीरं पुराणमौलिकल्लोलिनी चारुङ्गालसवालवालेन्दु कण्ठे भुजङ्गा चलदकुण्डलभ्रुसुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालां मृगाधिचर्मं रमुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि। प्रचन्नं प्रकृतं प्रगल्भं परेशमखण्डमयं भानुकोटिप्रकाशं त्रय्याकुलनिर्मूलनं शूलपाणि भयं भवानि प्रतिभावगम्यां करायकल्याणकल्पान्तकारि सदा सज्जनानन्दाता पुरारि चिदानन्दसन्दोहं महापहारि प्रसिद्ध प्रसिद्ध प्रभु मन्मथारि नयावद्मानाथो पादारविन्द भजन्ति हलोके परेवानराणां न तावत् सुखं संयङ्गापनाशं प्रहितं प्रभु सर्वभूतादिवासं न यानामि योगं तपं नैव पूजां नतोऽहं सदा सर्वदा सम्भुभ्यां जराजन्मदुःखोगतातव्यमानं प्रभो पाह्यापर्णमामि शम्भुं प्रभो पाह्यापर्णमामि शम्भो। हे शङ्कर हे स्वप्नेश्वर हे अकर्म कर्मदायक प्रभु जजमान मान कर मंगल कर प्रभु तुरु उन्नति कर सारा संसार समस्त सद्बुद्धि क्षय कर सद्बुद्धि फल प्राप्ति कर समस्त शत्रु व्याधि भय उपद्रव निवारण पूर्वक ऋण रोग दारिद्र पाप क्षुदप मृत्यु भय शोक मनस्ताप नश्यन्तु चिर सर्वदा भोले।